हरिः ॐ सहस्रशीरिखा पुरुषः सहस्राक्षः सहस्रपात सभो मिग्वं सर्वतस्पृतवात्यतिष्ठदशाङ्गुलं पुरुष एवेतगुं सर्पञ्जदभूतं जचभाव्यं हुतामृततवशेषानो जदन्नेनाधिरोहति एतावानश महिमातो जायाश्च पूरुकः पादोश विश्वाभूतानि त्रिवादशामृतं दिवि कृपाधूर्ध्व उदेत पुरुषः पादोषेह भवत् पुनः ततो विग्वं व्यक्रामशासनानसने अभि ततो विराड जायत विराजो अधिपूरुकः स जातो अत्यरिचत पश्चात् भूमिमधो पुरः तस्मादग्न्यात् सर्वहुतः संवृतं प्रकदाज्यं वसुस्ताश्चक्रे वायव्यानारण्य राम्याश्च जे तस्मादग्न्यात् सर्वहुतरिचः सामानि जग्निरे छन्दागुषि जग्निरे तस्माज्जदुस्तस्मादजायत तस्मादस्वा अजायन्त जे केचो भयादतः गावो अजग्निरे तस्माज्जाता अजापयः तञ्जग्न्यम्बरहिकि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च जे यत्पूर्वं व्यददुः कथिताभ्यकल्पयन् मुखं किमशासीत् किं बाहु किमोरोपात उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः पूरो तदश द्वेष्यः पद्व्यागुं शूद्रो अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखादग्निरजायत नाप्या आसीदन्तरिक्षगों शेष्णोद्योः समवर्तत पृथिव्यां भूमिर्दिशः श्रोत्रा तथा लोकान् अकल्पयन् यत्पूरुषेण हविका देवा जज्ञमतन्वत वसन्तो शासीदाज्यं ग्रीक्म इद्मः शरद्दविः सप्ताश तन्परिदय स्त्रीः सप्तसमिदः कृताः देवा जग्जज्ञन्तन्वाना अबध्नन् परुम पशुं जज्ञेन जज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः स चन्द्र यत्र पूर्वे साध्याः सन्ति देवाः।